नमः श्री यतिराजाय विवेकानंद सूरये सच्चित्सुख स्वरूपाय स्वामिने श्री गुरुभ्यो नमः। हरिः ओम। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। नमः श्री शंकरानंद गुरुपादाम्बुजन्मने सविलास महामोह ग्राहग्रासैककर्मणे। अस्तु, आरम्भं कुर्मः। महोदय, एकः प्रश्नः अस्ति। यः भोग्यः वस्तु वर्तते तस्य स्वरूपं तु ईश्वरेण सृष्टं, तस्य भिन्नमपि स्वरूपं नास्ति, किन्तु जीवः तर्हि कथं सृष्टवान् इति उच्यते? जीवस्य सृष्टत्वं कथमिति आमाम् तदर्थमेव इदं प्रकरणमस्ति। इतोपि प्रायः 10 अथवा 15 श्लोकाः तदर्थमेव सन्ति। इदानीं केवलम् आरम्भः कृतः, जीवः कथं स्रष्टा इति इदम् अनुवर्तते। प्रश्नोऽपि वर्तते, मध्ये मध्ये एतादृशः प्रश्नोऽपि अस्ति। स्वयं ग्रन्थकार एव कृत्वा समाधानं वक्ष्यति। किञ्चिदिव इदानीम् उक्त्वा अग्रे गच्छामश्चेत्, भोग्यं वस्तु ईश्वरेण सृष्टम्। तदानीं वस्तुस्वरूपमात्रम् ईश्वरेण सृष्टं, भोग्यत्वम् इति योऽयम् अंशः सः न ईश्वरेण सृष्टः। इदम् अङ्गीक्रियते न वा? भोग्यं वस्तु ईश्वरेण सृष्टं, वस्तुस्वरूपं तु वर्तते तथैव, तेनैव सृष्टं तत्। किन्तु किमर्थं सः सृष्टवान्? भोगार्थम्। अतः भोगस्य विषयः तद्वस्तु इति वक्तव्यम्। किन्तु भोगस्य विषयत्वं, भोग्यत्वम् इति यद्वर्तते तत्तु तेन न सृष्टम्। तत्रापि एवं शङ्का स्यात्, तदपि तेनैव सृष्टं भवतु, भोग्यत्वरूपमपि ईश्वरेणैव सृष्टं भवतु इति चेत्, तर्हि सर्वेषामपि भोगः समानः स्यात्। भोगो नाम सुखदुःखसाक्षात्कारः, सुखदुःखानुभवः इत्यर्थः। यदि भोग्यत्वमपि ईश्वरेण सृष्टं स्यात्, तर्हि सर्वेषां भोक्तॄणां समानः भोगः स्यात्। यथा घटः इति वस्तु वर्तते, अथवा पञ्चभूतानि सन्ति इति चिन्तयन्तु। पञ्चभूतानि सर्वैरपि समानतया व्यवह्रियन्ते। इयं पृथिवी, इमा आपः, अयं वायुः। एवञ्च पञ्चभूतेषु सर्वेषामपि समाना अवगतिर्भवति। तत्र एकैकः एकैकं वदति इति न। किन्तु अन्यत्र उच्यते वस्तुनि विकल्पो नास्ति। एकस्मिन्नेव वस्तुनि तदपि एतदपि इति वक्तुं न शक्यते। घटः वर्तते चेत् सः घट एव, पृथिवी चेत् पृथिवी एव, एवम् आपः तर्हि आप एव। इदं वस्तु किं वर्तते? किम् आपः अर्थात् जलम् अथवा पृथिवी इति पृष्टे सति, यदि पृथिवी तर्हि पृथिव्येव, पृथिवी अपि आपः अपि इति वक्तुं न शक्यते। अत एव प्रसङ्गात् इदमपि उच्यते, वेदान्ताः किं प्रतिपादयन्ति, किम् अद्वैतं द्वैतम् अथवा अन्यत्
इति प्रश्ने सति किमुच्यते? न सर्वमपि प्रतिपादितं, सर्वमपि तत्र उक्तम् उपनिषत्सु इति वक्तुं न शक्यते। कुतः? यदेकं तत्त्वं वेदान्तप्रतिपाद्यं तद्वैतमपि अद्वैतमपि इति परस्परं विरुद्धं प्रमाणभूता उपनिषत् कथं बोधयेत्? तद्वैतमपि अद्वैतमपि इति न वक्तव्यं, किन्तु अद्वैतमेव शास्त्रप्रतिपाद्यते। तद्वत् वस्तुस्वरूपं सर्वेषां समानं भवति, किन्तु तत्तद् भोक्तुः भोगः अन्यादृशो भवति। अतः अनेन गतदिने अनेके दृष्टान्ताः उक्ताः। एकमेव हृष्यत्येको मणिं लब्ध्वा इत्यादिना उक्तम्। एकमेव वस्तु सुखं जनयति, दुःखमपि जनयति। यथा बहवः दृष्टान्ताः भवन्ति। एकस्मिन् प्रकोष्ठे त्रयः उपविष्टाः, एकः घर्मः वर्तते, फ्यान् अपेक्षते इति फ्यान् चालयति। अपरः वदति एतत् फ्यान् नापेक्षितं, मम शैत्यं वर्तते, फ्यान् तु बाधकं वर्तते इति सः फ्यान् आफ् करोति। अन्यः तदेव इच्छति, तस्य तेनैव सुखं भवति, अस्य तेन दुःखं भवति। अपरः तृतीयः वर्तते, सः फ्यान् आफ् भवतु आन् वा भवतु अस्मिन् विषये उदासीनः सः। एवं सर्वमपि वस्तु लोके तत्तत् भोक्तृधीवशात् अन्यादृशं भोगं जनयति। अतः भोग्यत्वं जीवसृष्टम्। इदमेव अग्रे गच्छामि। इदमेव स्वीकृत्य ग्रन्थकारोऽपि अग्रे विस्तरेण कथयति। श्लोकसङ्ख्या 24। एवं तत्र आक्षेपः क्रियते, ननु योषित् विषयाणि, पूर्वम् एतदुक्तं खलु, योषित् विषये एकां योषितं दृष्टान्ततया स्वीकृत्य सा मातापि भवति, भार्या भवति, स्नुषा भवति, एकैव स्त्री इति तां स्त्रियं दृष्टान्तीकृत्य इदमुक्तं। तत्तत् भोक्तृधीवशात् एकमेव वस्तु, यथा मणिः इति उक्तम्, एकमेव वस्तु सुखदुःखमोहानां कारणं भवति। तत्र इदानीं प्रश्नः क्रियते, ननु योषित् विषयाणि भार्या स्नुषेत्यादि ज्ञानान्येव भिन्नान् उपलभ्यन्ते, न तु तद्विषयभूतायाः योषितः स्वरूपे भेदो दृश्यते। अतः प्रतियोगिधिया योषित् विद्यते इत्युक्तम् अयुक्तमिति शङ्कते नन्विति। अयमर्थः एकस्यां योषिति बह्व्यः दृष्टयः भवन्ति इति पूर्वमुक्तं। तत्र किं भवति, कश्चित् एनां भार्या इति मन्यते, अपरः स्नुषा इति मन्यते। तदानीं भर्तृदृष्ट्या सा भार्या भवति, अर्थात् एषा योषित् तस्य भार्यात्वेन विषयो भवति। एवमेव एषा योषित् स्नुषात्वेन विषयो भवति। तदानीं किं भवति, ज्ञानं भिद्यते, योषित् न भिद्यते। एकैव योषित् वर्तते, अत्र स्नुषा भार्या इति व्यवह्रियते चेदपि वस्तुगत्या एका एव योषित् वर्तते, योषित् न भिद्यते। किन्तु किं तर्हि भिद्यते, ज्ञानं भिद्यते। यतः भर्तुः जायमानं ज्ञानम् इयं भार्या इति, एवं श्वशुरस्य जायमानं ज्ञानम् इयं स्नुषा इति। एवं तत्तत् द्रष्टृभेदात् अथवा तत्तत् पुरुषभेदात् ज्ञानं भिद्यते, योषित् स्वरूपं तु एकं तथैव अस्ति इति शङ्कते। तदेव श्लोकेऽपि ननु ज्ञानानि भिद्यन्ताम्, योषित् विषयकं ज्ञानम् अन्यस्य अन्यस्य अन्यदन्यद् भवति। तथा च ज्ञानानि भिद्यन्ताम् अङ्गीक्रियते, आकारस्तु न भिद्यते। भोग्यत्वाकारः इति खलु उच्यते, तादृश आकारः कथं भिद्यते? यदि तत्तद्भोक्तृभिः सह सः आकारः सृष्टः इत्युच्यते, तर्हि सः दृश्येत खलु।
इदं श्वशुरेण सृष्टं स्नुषात्वम् एवमेव इदं भर्त्रा सृष्टं भार्यात्वं तथा तु नैव दृश्यते। तद्वदति योषिद्वपुष्यतिशयो न दृष्टो जीवनिर्मितः। योषित् तु दृश्यते किन्तु योषितः स्त्रियः वपुषि को वा अतिशयः भर्त्रा वा श्वशुरेण वा अन्येन वा सृष्टः सा तथैव वर्तते। अतः जीवेन सृष्टम् इति कथम् उच्यते इति शङ्का क्रियते। ननु ज्ञानानि भिद्यन्ताम् आकारस्तु न भिद्यते। योषिद्वपुष्यतिशयः न दृष्टः जीवनिर्मितः। स्त्रियः शरीरे कोऽपि अतिशयः जीवनिर्मितः श्वशुरेण भर्त्रा इत्येवं तादृश अतिशयः कोऽपि नैव दृश्यते इति शङ्का। तदा समाधानं वदति मयिवं मांसमयी योषित् काचिदन्या मनोमयी मांसमय्या अभेदेति भिद्यते हि मनोमयी। ज्ञानवैलक्षण्यस्य ज्ञेयवैलक्षण्य अविनाभूतत्वात् ज्ञेयाकारभेदः अङ्गीकर्तव्यः एव इत्याशयेन परिहरति। सिद्धान्ति किं वदति? अत्र ज्ञानवैलक्षण्यं भवतापि अङ्गीक्रियते खलु। ज्ञानं तत्तत् ज्ञातृभेदात् ज्ञानं भिद्यते इति भवतापि अङ्गीक्रियते। तर्हि अवश्यं ज्ञेयेपि वैलक्षण्यम् अङ्गीकर्तव्यम्। यतः परमात्मकं किञ्चित् ज्ञानं भवति चेत् तस्मिन् ज्ञाने यः विषयः सः विषयः तत्र वस्तुगत्या भवेत्। तद्वति तत्प्रकारकं ज्ञानं प्रमा इत्युच्यते। प्रमायां यः विषयः सः तत्र भवेदेव। भूतले घटः इति परमात्मकं ज्ञानं भवति इत्युक्तौ अवश्यं भूतले घटः भवेत्। न हि भूतले घटं विना अयं घटः इति परमात्मकं ज्ञानं जायते। तद्वत् प्रकृते एषा मम माता, एषा मम भार्या, एषा मम स्नुषा इत्येवं परमात्मकानि ज्ञानानि जायन्ते। तर्हि मातृत्वं, भार्यात्वं, स्नुषात्वम् इति धर्मः तत्र भवेदेव। तद् भ्रान्तिज्ञानं नास्ति। भ्रान्तिज्ञानं चेत् तर्हि सः धर्मः तत्र नास्ति इति वक्तुं शक्यते। किन्तु तत्सर्वं परमात्मकं ज्ञानं। तस्मात् किं वक्तव्यं? तस्मिन् ज्ञेये अथवा ज्ञेयभूतायां योषिते ज्ञानविषयत्वेन रूपेण कश्चन अतिशयः अवश्यं स्वीकर्तव्यः। न दृश्येत। विद्यमानं सर्वम् अवश्यं दृश्येते इति कथम्? अतः अदृष्टमपि अदृश्यमानमपि वैलक्षण्यं वर्तते। तदेव उपादयति। मयिवम् इति निराकृत्य मांसमयी योषित् काचित् अन्या मनोमयी। अर्थात् उक्त अनुभवस्य विद्यमानत्वात्, उक्त अनुभवो नाम तत्तत् भोक्तृभेदात् भिन्नानि भिन्नानि ज्ञानानि यस्मात् जायन्ते तस्मात् अत्र योषित् द्विविधा, एकैव योषित्। काचित् मांसमयी, काचित् मनोमयी। द्विविधा योषित्। मांसमयी योषित् यतः तत्र शरीरे मांसम् अथवा अन्ये धातवः सन्ति। मांसमयी योषित्, मांसमयं शरीरं वर्तते। तत्तु दृश्यते, अङ्गीक्रियते च। किन्तु काचिदन्या मनोमयी, मनोमयी अपि काचिदन्या वर्तते। कथं? तत्तत् ज्ञातृगत मनोवृत्तिवशात् योषित् तत्र भिद्यते। मांसमय योषिदपेक्षया अन्यः अतिशयः यदि तत्र न स्यात् तर्हि भर्ता एनां भार्या इति, अन्यः श्वशुरः स्नुषा इति कथं भेदेन व्यवहरेत्? अतः मांसमयी योषित् समाना अस्ति। पञ्च समानायां योषिति यस्मात् भिन्नाः व्यवहाराः जायन्ते तर्हि अवश्यमेव मांसमयस्वरूपापेक्षया अन्यदेकं रूपं वर्तते इति वक्तव्यं। तदेव मनोमयं रूपम्। मनोमयम् इति उच्यते अथवा धीमयम् इत्यपि उच्यते।
यतः मनो वा धीर्वा अन्तःकरणमेव। तस्मात् उक्त अनुभवस्य सत्त्वात् अवश्यं मांसमयी योषितेका मनोमयी योषितेका इति स्वीकर्तव्यम्। तत्र मांसमय्या अभेदेति मांसमयी योषितु अभिन्ना। वयमपि सिद्धान्तिनः मांसमयी योषित् द्विविधा अस्ति अथवा द्वे योषिते स्तः इति वयं न वदामः। मांसमयी तु योषितु एकैव, किन्तु भिद्यते हि मनोमयी। मनोमयी योषित् भिद्यते। मनोमयी योषित् इति तत् कथं भवति इत्युक्तौ तत्तत् भोक्तृवशात् तत्र भोक्ता भिद्यते। भोक्तुः भेदात् भोक्ता एव ज्ञाता ज्ञानं भिद्यते इति वक्तव्यं। ज्ञातुः भेदात् ज्ञानं भिद्यते। ज्ञानभेदश्च अवश्यं ज्ञेयवैलक्षण्य ज्ञेयभेदपूर्वकः। यदि ज्ञेये भेदो नास्ति तर्हि परमात्मकं ज्ञानं कथं भिद्येत? अतः अन्या मनोमयी योषित् स्वीकर्तव्या, सा भिद्यते। मनोमयी योषित् श्वशुरस्य अन्या, पुत्रस्य अन्या, भर्तुः अन्या इत्येवं भवति। तदा तत्र पुनः शङ्कते, ननु भ्रान्त्यादिस्थले बाह्यविषय अभावात् तत्रत्यं वस्तु मनोमयम् अस्तु, प्रमितिस्थले तु तदनुपपन्नं बाह्यवस्तुनः सत्त्वात् इति शङ्कते। एवं शङ्का भ्रान्तिस्थले किं भवति? भ्रान्त्यादि इति पदं वर्तते। आदिपदेन कः अर्थः दृश्यते इति श्लोके एव स्पष्टः वर्तते। भ्रान्तिस्थले तु बाह्यविषयो न भवति। यथा शुक्तौ रजतं दृश्यते, तत्र बाह्यं रजतम् इति नास्त्येव किमपि, तथापि रजतं दृश्यते। तर्हि विषयस्य अभावेपि तद् दृश्यते इत्युक्तौ अवश्यं जायमानं ज्ञानं भ्रान्ति। तदेव भ्रान्तिरूपं ज्ञानं मनोमयम् इत्युच्यते। भ्रान्तिज्ञाने यः विषयः सः मनोमयः विषयः। कुतः? भौतिकस्य विषयस्य तत्र अभावात्। एवञ्च भ्रान्तिस्थले इदम् अङ्गीकर्तुं शक्यते। यथा शुक्तौ रजतं मनोमयम्, एवं रज्जौ सर्पः मनोमयः। तथैव अत्र श्लोके आयाति स्वप्ने बहून् पदार्थान् पश्यामः। तत्र बाह्यविषयः कोऽपि नास्ति, सर्वं नूतनं वर्तते। तत्र बाह्यविषयस्य अभावेपि विषय एव कोऽपि नास्ति इति वक्तुं न शक्यते। कुतः? विषयः अनुभूयते, अनुभूयमानस्य निराकरणं कर्तुं न शक्यते। अनुभूयते चेदपि पश्चात् बाध्यते खलु, अतः कथम् अङ्गीकर्तव्यम् इति चेत् पश्चात् बाध्यता नाम प्रतीतिकाले प्रतीतं न वा। प्रतीतिकाले विषयस्य अभावे कथं प्रतीतिर्जाता? पश्चात् बाधः भवति चेदपि प्रतीतिकाले कथं प्रतीतिर्जाता यदि विषयो नास्ति? अत एव खलु अस्माभिः भ्रान्तिस्थले अनिर्वचनीयख्यातिः स्वीक्रियते। अवश्यं भ्रान्तेः बाध्यमानत्वेपि भ्रान्तिकाले तु विषयस्य अबाधात् विषयस्य सत्त्वम् अङ्गीकर्तव्यम्। एवञ्च नेदं रजतम् इति बाधोत्तरं रजतं माभूत्, किन्तु इदं रजतम् इति प्रतीतिकाले अवश्यं किञ्चित् रजतं तत्र वर्तते। तद् रजतं व्यावहारिकं माभूत्, किन्तु तत् प्रातिभासिकम् इत्युच्यते। एवञ्च इदं रजतम् इति भ्रान्तिज्ञाने यत् रजतं दृश्यते तत् प्रातिभासिकम्। एवमेव स्वप्ने बाह्यस्य विषयस्य अभावेपि यद्वस्तु दृश्यते तत् प्रातिभासिकम्। एवञ्च एतादृशस्थलेषु इदं सम्भवति। किन्तु उक्तस्थले एकस्यां योषिति अनेकविधं ज्ञानम् उत्पद्यते, तत्तु न भ्रान्तिज्ञानम्। तर्हि भ्रान्तिज्ञान भिन्न परमात्मकज्ञाने तद्विषयं चेत् मनोमयमिति कथम्?
यस्मिन् ज्ञाने भौतिकः एव विषयः सः न मनोमयः। तर्हि मनोमयः कुत्र? भ्रान्तिज्ञाने विषयः, परमात्मकज्ञाने भौतिकः पदार्थः विषयः इति तस्य शङ्का। भ्रान्त्यादिस्थले बाह्यविषयाभावात् तत्रत्यं मनोमयमस्तु, प्रमितिस्थले तु परमात्मकं ज्ञानं यत्र जायते तदनुपपन्नं मनोमयं वस्तु अनुपपन्नं। कुतः? बाह्यवस्तुनस्तत्त्वात्। बाह्यं वस्तु वर्तते खलु, अत एव आपणे रजतं वर्तते इति कृत्वा आपणे दृश्यमानं रजतं मनोमयम् इति उच्यते। कुतः? भौतिकं रजतं तत्र अस्ति, आपणे विद्यमानं रजतं न मनोमयम्। तत् परमात्मकज्ञाने विषयः भवति, अत एव तद् बाह्यं वस्तु न मनोमयम् इति शङ्का। तद् श्लोकेन कथयति, भ्रान्तिस्वप्नमनोराज्य स्मृतिष्वस्तु मनोमयं जाग्रन्मानेन मेयस्य न मनोमयतेति चेत्। एवं शङ्का। भ्रान्तिज्ञाने बाह्यः विषयः नास्ति, अतः विषयः मनोमयो भवति। स्वप्ने बाह्यः विषयः नास्ति, तर्हि सोऽपि विषयः मनोमयः भवति। एवं मनोराज्यं नाम मन एव बाह्यस्य विषयस्य अभावेपि स्वयमेव स्वस्य रुच्यनुसारं यत्किञ्चित् कल्पयति। इदं तु अस्माकमपि अनुभवे वर्तते। बाह्यं किञ्चित् वस्तु न भवति, स्वप्नावस्थापि नास्ति, जाग्रदवस्था एव। मनः स्वयमेव यत्किञ्चित् स्वयमेव कल्पयति, तत् मनोराज्यम् इत्युच्यते। तत्रापि तथैव मनोमयः विषयः अस्ति। एवं स्मृतिषु, स्मृतिरपि तथैव। स्मृतौ यः विषयः ज्ञायते सः न सन्निहितः, असन्निहितविषयकं ज्ञानं। पूर्वम् अनुभवः, संस्कारः, इदानीं स्मृतिः। स्मृतौ विषयः सन्निहितो न भवति, तेन सोऽपि विषयः मनोमयः अस्ति। किन्तु जाग्रन्मानेन मेयस्य न मनोमयतेति चेत्, जाग्रन्मानेन मेयस्य इत्युक्तौ जाग्रदवस्थायां प्रमाणस्य यत् प्रमेयं विषयो भवति तत्तु न मनोमयं, न तस्य मनोमयता। जाग्रन्मानेन, जाग्रत अवस्थायां प्रत्यक्षादिप्रमाणेन यज्ञायते तस्य मेयस्य तु न मनोमयता। मानेन प्रत्यक्षादिप्रमाणेन मेयस्य प्रमेयस्य इत्यर्थः इति व्याख्यानम्। तदानीं सिद्धान्ति किं वदति अत्र? प्रमितिस्थले बाह्यं विषयसत्त्वम् अङ्गीकरोति। सिद्धान्ति वदति सत्यं मनोमयं वस्तु इति वदता मयापि बाह्यस्य वस्तुनः निराकरणं न क्रियते। बाह्यं वस्तु भवतु नाम, किन्तु मनोमयोऽपि विषयः वर्तते। पूर्वमुक्तं खलु, मांसमयी योषितु वर्तते, न तां वयं निराकुर्मः, किन्तु तया सह मनोमयी अपि योषितं वर्तते। एवं सर्वेष्वपि जागृत्काले ये विषयाः प्रतीयन्ते तत्र बाह्याः विषयाः भवन्तु नाम तैः सह मनोमयोऽपि विषयः वर्तते इति इदम् अस्माभिरुच्यते। तद्वदति श्लोकेन, बाढं मानेतु मेयेन योगात् स्याद् विषयाकृतिः भाष्यवार्तिककाराभ्याम् अयमर्थ उदीरितः। कथं तर्हि तद्विषयस्य मनोमयत्वमुच्यत इत्यत आह माने त्विति। बाढम् इत्यङ्गीकरोति, अर्थात् बाह्यविषयसत्त्वम् अङ्गीकरोति, किन्तु तेन सह विवक्षितः विषयः उच्यते। माने तु, माने विषयाकृतिस्तु, माने तु मेयेन योगात् स्यात् विषयाकृतिः इति वर्तते। तस्य एवम् अन्वयः, माने विषयाकृतिस्तु तस्य मेयेन योगात् स्यात्, योगः सम्बन्धः। माने विषयाकृतिस्तु तस्य नाम मानस्य प्रमाणस्य
मेयेन सम्बन्धात् भवति। माने तु मेयेन योगात्। परमात्मकं ज्ञानं कथं जायते इत्युक्तौ प्रमाणं प्रमेयं प्रति प्रवर्तते। यथा अयं घटः इति ज्ञानं जायते चेत् तत्र कथं तद् ज्ञानं जायते इति सम्यक् ज्ञातव्यं। तदानीमेव अस्य वा अग्रिमश्लोकस्य वा अर्थः स्फुटं ज्ञायते। किं कथं तत्र जायते अयं घटः इति ज्ञानम् इति विचार्यमाणे वेदान्तपरिभाषादिग्रन्थेषु अयमर्थः उक्तः। अत्र ज्ञातानाम् अन्तःकरणविशिष्टं चैतन्यम्। अन्तःकरणं च देहे वर्तते, विषयस्तु बहिर्वर्तते। विषयाकार अन्तःकरणवृत्तिः यदि न जायेत तर्हि परस्परं सम्बन्धो न भवति। अन्तःकरणम् अन्यत्र, विषयः अन्यत्र। कथं तर्हि अनयोः सम्बन्धः भवति इति चेत् वृत्तिद्वारा। तत्र घटचक्षुरिन्द्रिययोः सन्निकर्षे सति इदं ज्ञानं जायते। तत्रापि क्रमः वर्तते। तत्र सन्निकर्षवशात् मनः विषयदेशं गन्तुं प्रभवति। तदानीं चक्षुरादि इन्द्रियद्वारा, इन्द्रियं तु द्वारभूतं किञ्चित् अपेक्षितं, श्रोत्रं वा चक्षुर्वा अन्यद्वा, तत्र विषयदेशम् इदम् उभयं गच्छति, श्रोत्रेन्द्रियम् एवं चक्षुरिन्द्रियम्। चक्षुरिन्द्रियद्वारा मनः विषयदेशं गच्छति। गत्वा किं करोति? यदा विषयं प्रति मनः गच्छति तद्यद् गमनं, मनसः विषयं प्रति गमनं, तेन स्वयं मन एव तं विषयाकारं प्राप्नोति। विषयेण सम्बद्धं भवति मनः अथवा अन्तःकरणं, तेन स्वयं तद्रूपं प्राप्नोति, तद्रूपेण स्वयं परिणमते। अयमेव वृत्तिः इत्युच्यते, परिणामः। मनसः यः विषयाकारेण परिणामः अयमेव वृत्तिः। एवञ्च वेदान्तरीत्या कथं भवति? ज्ञानस्य नित्यत्वात् अयं घटः इति ज्ञानम् उत्पद्यते इति न। यद्यपि लोकरीत्या तथा वदामः अथवा नैयायिकदीमतसाधारण्येन कदाचित् वदामः ज्ञानम् उत्पद्यते, किन्तु सत्यं ज्ञानमनन्तं ब्रह्म इति ज्ञानस्य ब्रह्मस्वरूपत्वावगमात् ज्ञानस्य नित्यत्वात् नैव जायते। तर्हि घटज्ञानं जायते इत्यस्य कोऽर्थः? घटाकारा वृत्तिर्जाता। घटाकारवृत्तौ प्रतिबिम्बितं चैतन्यमेव घटज्ञानम् इत्युच्यते। तच्च घटज्ञानं केवलचैतन्यरूपेण नित्यं, किन्तु घटाकारवृत्तौ प्रतिबिम्बितं सत् अनित्यम्। एवञ्च वृत्तेरनित्यत्वात् ज्ञानेऽपि लोकानाम् अनित्यत्वभ्रान्तिः। एवं स्थिते अन्तःकरणं विषयदेशं गत्वा यदा विषयाकारेण परिणमते तदानीं किं भवति? प्रमाणप्रमेयसंयोगो जातः। यतः देवदत्तः प्रमाता, घटः प्रमेयः, येयम् अन्तःकरणस्य वृत्तिः सा वृत्तिः प्रमाणम्। कुतः? प्रमाणेन हि प्रमेयं प्रकाश्यते। प्रकृते वृत्तौ सत्यां विषयः प्रकाशते, तस्मात् वृत्तिः प्रमाणम् अथवा शास्त्रे प्रमाणचैतन्यम् इत्यपि उच्यते। यदा प्रमातुः प्रमाणप्रमेयसंयोगो जातः, देवदत्तस्य अन्तःकरणवृत्त्या घटेन सह सम्बन्धो जातः, तदा घटः प्रकाशते। तदानीं तन्मन एव, मनः अथवा अन्तःकरणं तदेव घटरूपेण परिणमति। एवं यदि घटरूपेण परिणामो न स्यात्, अर्थात् वृत्तिः न स्यात्, तर्हि वृत्तौ चैतन्यस्य प्रतिबिम्बः अर्थात् ज्ञानं कथं जायेत? तस्मात् विषयाकारेण अन्तःकरणस्य परिणामः स्वीकर्तव्यः। बाढं माने तु मेयेन योगात् स्यात् विषयाकृतिः।
नन्विदं स्वकपोलकल्पितमित्याशङ्क्य आह भाष्येति। किम् एषा विषयरूपेण मनः परिणमते इति एषा प्रक्रिया भवतैव उच्यमाना वर्तते इति चेत् न, मयैव नोच्यते। मया किमुक्तं भाष्यवार्तिककाराभ्याम् अन्यैश्च आचार्यैः यदुक्तं तदेव उच्यते, मया स्वयं न कल्प्यते एतत्। भाष्यवार्तिककाराभ्यां भाष्यकारः वार्तिककारश्च द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकमपि सम्बध्यते। एवञ्च कारः भाष्यकारः वार्तिककारः इति एताभ्याम् अयमर्थः उक्तः। अयमर्थो नाम कः? मेयाकारेण मनसः परिणामः। अग्रेपि विवृणोति। भाष्यकारवचनम् उदाहरति। मूषासिक्तं यथा ताम्रं तन्निभं जायते तथा रूपादीन् व्याप्नुवच्चित्तं तन्निभं दृश्यते ध्रुवम्। एवं भाष्यकारैः उक्तं ताम्रं यदा मूषायाम् आसिक्तम् अर्थात् तस्य सेचनं यदा जायते तदा तन्निभं भवति, तत्सदृशं भवति। भवद्भिः इदं दृष्टं स्यात्। लोहैः यदा प्रतिमा निर्मीयते यथा ताम्रस्य, तदानीं कथं क्रियते? आदौ तस्य द्रवावस्था सम्पाद्यते वह्निना, अनन्तरं तत् द्रवीभूतं ताम्रं मूषायां निवेश्यते। मूषा इत्युक्तौ मूसा इत्यपि उच्यते। यत्र लोहस्य स्थापनेन मूषाकार एव लोहस्याद्भवति, प्रतिमा भवति। एवञ्च सा मूषायां यदा ताम्रं निक्षिप्तं भवति तदानीं ताम्रस्य कः आकारः आगतः? इदानीं मूषायाः यः आकारः स एव। तम् अर्थं स्वीकृत्य वदति व्याख्याने, यथा द्रुतं नाम द्रवावस्थां गतं, यथा द्रुतं ताम्रं मूषायां सिक्तं सत् तन्निभं जायते, तत्सदृशं जायते, तत्समानाकारवद् भवति। मूषायाः यः आकारः स एव ताम्रस्यापि भवति। तथा द्वितीयान्तं रूपादीन् इत्यादि। रूपादीन् विषयान् व्याप्नुवत् विषयीकुर्वत् चित्तं, चित्तं विषयीकुर्वत् शत्रुप्रत्ययः, चित्तं रूपादीन् विषयीकरोति व्याप्नोति, तथा व्याप्नुवत् चित्तं। ध्रुवम् इत्युक्तौ अवश्यं तन्निभं दृश्यते उपलभ्यते, तन्निभं दृश्यते, विषयाकारं दृश्यते। विषयस्य यः आकारः तमेव आकारं प्राप्नोति चित्तम्। अयम् अर्थः तैः उक्तः, स्वयं भाष्यकारेणैव उक्तः, चित्तं विषयाकारं प्राप्नोति। अत एव अस्माकं ज्ञानं जातम्, अत एव अग्रे सुखं दुःखं वा। यतः चित्तं यदि एवं न परिणमेत तटस्थं किञ्चित् वस्तु सुखं दुःखं वा नोत्पादयति। अस्माकं चित्तेन सह तस्य सम्बन्धः स्यात्। यथा अस्माकं भयं भवति, पुरतः कश्चन व्याघ्रः आगतः, तर्हि व्याघ्रं पश्यताम् अस्माकं भयं भवति। तर्हि इदानीमेव सः व्याघ्रः उत्पन्नो वा, एतावत्पर्यन्तं नासीद् वा इति चेत्, एतावत्पर्यन्तमपि आसीदेव खलु, तत्र अरण्ये सः आसीदेव, इदानीमत्र आगतः, अरण्ये तु सः आसीदेव। तदानीं किं वक्तव्यम्? अरण्ये सः वर्तते चेदपि अस्माकं मनसः तस्य च एतावता सम्बन्धः नासीत्, इदानीं सम्बन्धो जायते। एवञ्च मनः यस्मात् तेन सम्बद्धं तदा तत् सदृशाकारं प्राप्नोति। व्याघ्रो वा भवतु, अन्यः घटो वा, यः कश्चन विषयः, तद्रूपं प्राप्नोति मनः। अत एव तत्र पार्श्वे कश्चन अस्ति, सः व्याघ्रं न दृष्टवान् चेत् तस्य भयं न जायते।
कुतो न जायते? यस्मात् तस्य मनः तथा विषयदेशं दत्वा मनोरूपम् अर्थात् तस्य मनः तत्र गत्वा तत्सदृशम् आकारं न प्राप्नोति। तस्मात् अयम् अर्थः अवश्यम् अङ्गीकर्तव्यः। अपरः दृष्टान्तः कस्मिन् अर्थे? चित्तं विषयाकारं प्राप्नोति, यादृशो विषयः चित्तं तादृशं भवति इत्यत्र अन्यः दृष्टान्तः दीयते। तत्र व्याख्याने शङ्का प्रदर्शिता, ननु ताम्रादेः अग्निसम्पर्कात् धृतस्य मूषानिषिक्तस्य कठिनमूषाभिघातेन शैत्यापत्तौ मूषाकारापत्तावपि। ताम्रस्य मूषाकारः कथं जातः इति चेत् ताम्रं धृतम् आसीत्, द्रवावस्थायाम् आसीत्, कुतः? तदपि अग्निसम्पर्कात्। अनन्तरं मूषायां तस्य स्थापनं जातं। मूषायां स्थापने सति मूषायाः काठिन्यात् तत्र इदम् अन्तः स्थापितं ताम्रमपि यदा शैत्यं प्राप्नोति तदा कठिनं भवति। शैत्ये सति काठिन्यमायाति खलु, इदम् अन्यत्रापि दृष्टं। तदा शैत्यापत्तौ मूषाकारापत्तावपि, मूषायाः यः आकारः तमेव तत्र ताम्रं प्राप्नोति। इदं तु अङ्गीकर्तुं शक्यते, किन्तु बुद्धेरमूर्तायाः ताम्रादिविलक्षणायाः विषयव्याप्तावपि कुतस्तदाकारापत्तिः इत्याशङ्क्य दृष्टान्तान्तरमाह। अत्र एवम् अस्वारस्यं कथम् इत्युक्तौ, तत्र तु ताम्रस्य मूर्तत्वात् मूषाकारप्राप्तिः भवतु। अत्र तु बुद्धिः अमूर्ता वर्तते, बुद्धेः कोऽपि आकारः नास्ति। तर्हि ताम्रविलक्षणा एषा, ताम्रस्य तु आकारः वर्तते। अतः यथा ताम्रं तथा चित्तम् इति वक्तुं न शक्यते। तस्मात् कथं तदाकाराप्तिः, कथं विषयाकारप्राप्तिः इति अस्मिन् दृष्टान्ते अस्वारस्य मनसि विधाय दृष्टान्तान्तरमाह व्यञ्जको वा इति। एवं वर्तते श्लोकः। व्यञ्जको वा यथालोकः व्यङ्ग्यस्याकारतां यात् सर्वार्थौ व्यञ्जकत्वाद्धीः अर्थाकारा प्रदृश्यते। व्यञ्जको वा यथालोकः, यथा वा व्यञ्जकः आलोकः व्यङ्ग्यस्य आकारतां यात् प्राप्नुयात्। व्याख्याने यथा वा व्यञ्जकः प्रकाशकः आलोकः आतपादिः, आतपादिः प्रकाशः आलोकः व्यञ्जकः इत्युच्यते। कुतः? व्यञ्जयति, प्रकाशयति। अन्धकारे कश्चन घटः वर्तते चेदपि सः आकारः अस्माभिर्न ज्ञायते, यस्मात् तत्र व्यङ्ग्यस्य घटस्य सत्त्वेपि व्यञ्जकः प्रकाशो नास्ति। प्रकाशः व्यञ्जकः, घटादिपदार्थः व्यङ्ग्यः। अतः प्रकाशः व्यङ्ग्यः इति तु सर्वैः अङ्गीकरणीयं, किन्तु तेन सह अयमपि अर्थः तत्र ज्ञातव्यः। यदा व्यङ्ग्यं प्रकाशयति प्रकाशः आलोकः, तदा आलोकस्य कः आकारः भवति? आलोकस्य घटादिवस्तुप्रकाशनावसरे आकारः कः भवति? स्वयमेव कश्चन आकारः नास्ति, कस्य? आलोकस्य। किन्तु यः आकारः तद्वस्तुनः स एव आकारः स्यात्। तथा वा अन्यत्र उच्यते जलस्य, किन्तु जलं मूर्तं ताम्रवत्। अत्र तु अमूर्तस्यैव आलोकस्य इदमुच्यते। स्वयं आकारहीनोऽपि आलोकः व्यङ्ग्यस्य यः आकारः तं प्राप्नोति। यदि तथा न प्राप्नोति तर्हि व्यङ्ग्यस्य प्रकाशेव न स्यात्।
अतः व्यङ्ग्यस्य प्रकाशो जातः इत्युक्तौ व्यञ्जकः व्यङ्ग्यस्य रूपं प्राप्नोति। यथा वा व्यञ्जकः प्रकाशकः आलोकः आतपादिः व्यङ्ग्यस्य प्रकाश्यस्य घटादेः आकारताम् आकारवत्ताम् इयात् इति अस्ति। कुत्र अस्ति? व्यञ्जको वा यथा लोको व्यङ्ग्यस्याकारताम् इयात् प्राप्नुयात्। एवं धीः उत्तरार्थे धीरपि सर्वार्थस्य व्यञ्जकत्वात् यथा आलोकः व्यञ्जकः तद्वदेव धीरपि धीः अर्थात् बुद्धिः अन्तःकरणं तदपि सर्वार्थस्य व्यञ्जकं सर्वम् अर्थं प्रकाशयति। अतएव किं कथं भवति? घटः वर्तते, आलोकः अस्ति, अन्या सामग्री वर्तते, तथापि घटज्ञानं न जातं। कुतो न जातं? यतः घटज्ञानं नाम अन्तःकरणस्य परिणामः, घटाकारपरिणामः। किन्तु यदि मनसा सह तस्य घटस्य सम्बन्धः एव न जातः तर्हि कथं जायेत? अयं घटः इति ज्ञानं कथं जायेत? अतः मनसा सह सम्बन्धः अवश्यं भवेदेव। यदा मनसा सम्बध्यते तदा ज्ञानम् उत्पद्यते। अन्या सामग्री अपेक्षते एव, तेन सह मनः अपि अवश्यं भवेत्। एवञ्च मनः विषयाकारं प्राप्नोति। धीः इत्युक्तं धीः वा भवतु, बुद्धिः, मनो वा अन्तःकरणमेव तत् सर्वार्थव्यञ्जकं तत् बुद्ध्या किं प्रकाश्यते, किं व्यज्यते इति चेत् सर्वमपि व्यज्यते, सर्वमपि पदार्थं प्रकाशयति व्यञ्जयति बुद्धिः। सर्वार्थस्य व्यञ्जकत्वात् सकल पदार्थ प्रकाशकत्वात् अर्थाकारस्य सकल पदार्थ प्रकाशकत्वात् अर्थाकारा अर्थस्य आकार इव आकारो यस्याः स अर्थाकारा इत्युच्यते। अस्य अयमर्थो भवति एवमस्ति। यथा व्यञ्जकः प्रकाशः व्यङ्ग्यस्य आकारं प्राप्नोति तथैव चित्तमपि व्यङ्ग्यस्य विषयस्य आकारं प्राप्नोति। अत एव अस्माकम् अनुभवः घटज्ञानम्। अहं घटज्ञानवान्। कोऽर्थः? घटज्ञानं नाम घटाकार अन्तःकरणवृत्तिः। अहं घटाकार अन्तःकरणवृत्तिमान्। अनेन इदं ज्ञायते यत् अन्तःकरणस्यापि विषयाकारेण परिणामः वर्तते। सर्वार्थव्यञ्जकत्वात् धीः अर्थाकारा प्रदृश्यते। अग्रे इदानीं वार्तिककारवचनमाह। भाष्यवार्तिककाराभ्याम् अयमर्थः उक्तः इति खलु उक्तं पूर्वं। तत्र भाष्यकाराणां मतं यथावता उक्तम्। अग्रे वार्तिककाराणां वचनम् एवं वर्तते। मातुर्मानाभिनिष्पत्तिः निष्पन्नं मेयमेति तत् मेयाभिसङ्गतं तच्च मेयाभत्वं प्रपद्यते। अयमर्थः मातुः मानाभिनिष्पत्तिः। माता इत्युक्तौ प्रमाता, एवं मेयम् इत्युक्तौ प्रमेयम्। मातुः पञ्चमी। मातुः इत्यस्य विवरणं साधिष्ठानबुद्धिस्थ चिदाभासरूपात् प्रमातुः। माता नाम प्रमाता, स च कीदृशः इति चेत् साधिष्ठानबुद्धिस्थ चिदाभासरूपात्।
साधिष्ठाना बुद्धिः यतः बुद्धेः अचेतनत्वात् चैतन्यरूपम् अधिष्ठानम् अवश्यम् अपेक्षितं तेन चैतन्यबुद्ध्योः संयोगात् यः चिदाभासः उत्पन्नः स एव जीवः स एव प्रमाता तस्मात् प्रमातुः मानाभिनिष्पत्तिः मानस्य अभिनिष्पत्तिः मानस्य उत्पत्तिः किं तत्र मानशब्देन किमुच्यते इति चेत् साभास अन्तःकरणवृत्तिरूपस्य अभिनिष्पत्तिः उत्पत्तिर्भवति इति शेषः अत्र मान अभिनिष्पत्तिः उत्पत्तिः भवति इति योजनीयं पदम् एवञ्च मानस्य अभिनिष्पत्तिर्भवति मानस्य साभासं नाम आभासेन सहितं साभास अंतःकरणवृत्तिरूपस्य अभिनिष्पत्तिः अंतःकरणवृत्तिरूपं प्रमाणं पूर्वमिदम् उक्तं देवदत्तः प्रमाता घटः प्रमेयः अयं घटः इति ज्ञानं प्रमा घटाकारवृत्तिः प्रमाणं तदेव मानं घटाकारवृत्तिः किमर्थं प्रमाणम् इत्युच्यते इत्युक्तौ येन प्रमेयस्य प्रकाशः तत् प्रमाणं वृत्तौ सत्यां प्रमेयस्य प्रकाशो भवति तस्मात् वृत्तिः मानम् अथवा प्रमाणं वृत्तिः कथं निष्पद्यते इति चेत् प्रमातुः सकाशात् वृत्तिः उत्पद्यते तत्र प्रमाता अंतःकरणविशिष्टं चैतन्यं देवदत्तादिरूपं तस्मात् वृत्तिः अभिनिष्पद्यते उत्पद्यते अस्तु अग्रे किम् इति चेत् निष्पन्नं मेयमेति तत् मानम् अर्थात् मानरूपा वृत्तिः निष्पन्नम् उत्पन्नं तत् माने मेयं घटादिरूपमेति प्राप्नोति मेयम् एति प्राप्नोति कः प्राप्नोति तत् मानम् अर्थात् अन्तःकरणवृत्तिः मेयम् एति प्राप्नोति मेयेन विषयेण सह सम्बन्धं प्राप्नोति अनन्तरं किञ्च तन्मानं मेयाभिसङ्गतं तच्च तत् मानं वृत्तिः मेयेन अभिसङ्गतं प्रमेयेण सम्बद्धं सत् मेयाभत्वं मेयस्य आभा इव आभा कान्तिः मेयस्य आभा इव आभा यस्य तन्मेयाभं तस्य भावः तत्त्वं मेयाभत्वम् अर्थात् मेय समानाकारतां प्रपद्यते प्राप्नोति इत्यर्थः प्रथमतः वृत्तेः उत्पत्तिः अनन्तरं विषयदेशं प्रति गमनं तेन विषयस्य वृत्तेश्च सम्बन्धः तेन विषयाकारप्राप्तिः इति क्रमः तत्र मेयाभिसङ्गतं तच्च तत् प्रमाणं प्रमेयेण सह सम्बद्धं सत् मेयाभत्वं प्राप्नोति मेयस्य समानम् आकारं प्राप्नोति यादृशं मेयं तादृशमेव आकारं प्राप्नोति वृत्तिः इति अन्तःकरणस्य वृत्तिद्वारा विषयदेशं प्रति गमनं विषयाकारप्राप्तिः इति अयमर्थः वार्तिककारैरप्युक्तः भवत्वेवं प्रकृते किमायातम् एतत् सर्वमत्र किमर्थमुच्यमानमस्ति इति चेत् सत्येवं विषयौ द्वौ स्तः एवं सति नाम अन्तःकरणस्य विषयाकारेण परिणामी सिद्धे सति द्वौ विषयौ स्तः सर्वत्रापि ज्ञानेषु विषयद्वयं भवति सत्येवं विषयौ द्वौ स्तः घटौ मृन्मयो माननीयस्य साक्षिभास्यस्तु धीमयः द्वौ विषयौ स्तः मांसमयी योषित् मनोमयी योषित् इत्युक्तरीत्या अत्रापि द्वौ विषयौ एकः मृन्मयः अपरः धीमयः मृन्मयः घटस्थु प्रमातुः वृत्तेः उत्पत्तेः पूर्वमपि वर्तते एव
पूर्वमेव सः आसीत् मृण्मयः घटः, तेन सह अन्तःकरणस्य सम्बन्धो जायते, सः एकः। द्वितीयः कः? धीमयः। उक्तरीत्या विषयसम्बन्धे सति अन्तःकरणस्य विषयाकारेण परिणामः सः मनोमयः अथवा धीमयः। अग्रे एवं मध्ये शङ्का क्रियते, उत्तरार्धम् अवतारयति व्याख्यानकारः, ननु मृण्मयघटस्य इव मनोमयघटस्य तेनैव मनसा गृहीतुम् अशक्यत्वात्। एवं शङ्का क्रियते, मृण्मयः घटः प्रागेव अस्ति, तेन सह सम्बन्धे सति, मनसः सम्बन्धे सति सः घटः प्रकाशते, मनसा मृण्मयः घटः गृह्यते। मृण्मयस्य घटस्य ग्रहणं मनसा सम्भवति, तथा च सः घटः मनसा ज्ञायते, मनसा दृश्यते इति वक्तुं शक्यं। किन्तु प्रश्नः कः? ग्राहकान्तर अभावात् मनोमयघटस्य तेनैव मनसा गृहीतुम् अशक्यत्वात्। मृण्मयः घटः मनसा गृहीतः, इदानीं मनोमयः घटः अपि निष्पन्नः, इमं कः गृह्णाति? मनोमयं घटं मन एव गृह्णाति, यथा मृण्मयं घटं गृह्णाति इति तु न वक्तव्यम्। यतः स्वयं मनोमयस्य मनसः परिणामः सः मनोमयः घटः। मनसः परिणामः मनोमयः घटः इत्यस्य कोऽर्थः? घटरूपेण मनः तिष्ठति। मृगः परिणामः घटः इत्युक्तौ घटरूपेण मृत् तिष्ठति। तद्वत् मनोमयः घटः घटरूपेण मनः तिष्ठति। तर्हि घटरूपेण स्थितं मनः अथवा मनोमयं घटं कः गृह्णाति? मनस्तु ग्राह्यकोटौ स्थितः, अतः ग्राहको न भवति। तर्हि केन गृह्यते? सः मनोमयः घटः। ग्राहकान्तर अभावात् अन्यः कश्चन गृह्येत। अन्यः इत्युक्तौ कः सः इति वक्तव्यम्। अन्यः कोऽपि नास्ति। कः वर्तते अन्यः? अन्यत् मनः नास्ति, अन्यः आत्मा नास्ति। तर्हि ग्राहकान्तर अभावाच्च असिद्धिरेव। अतः इदानीं मनोमयस्य घटस्य ग्रहणस्यैव असम्भवात् तदसिद्धं, मनोमयः घटः असिद्धः। तदा सिद्धान्ती वदति ग्राहकान्तर अभावः असिद्धः। अन्यः ग्राहकः नास्ति इति खलु भवद्भिरुच्यते, तथा न, अन्यः ग्राहकः अस्ति। कः सः? मृण्मयो मानमेयः स्यात्। प्रमाणेन मृण्मयस्य घटस्य ग्रहणं जातं, साक्षिभास्यस्तु धीमयः। धीमयः कथं गृह्यते? मनोमयः कथं गृह्यते? साक्षिभास्यः। साक्षिणा मनोमयः घटः भास्यते, प्रकाश्यते, गृह्यते। कोऽयं साक्षी? कुतः आगतः इति चेत् कुतश्चिन्न नागतः, सः अत्रैव वर्तते। स एव मनोमयं गृह्णाति। अत्रैव वर्तते चेत् कुतः इतः प्राग् न गृहीतवान्? यतः इतः प्राक् मनसः घटरूपेण परिणामः नासीत्। इदानीं मनः घटरूपेण परिणतम्, अतः इदानीं प्रकाशयति। एवञ्च यदा मनः घटरूपं प्राप्नोति तदा सः प्रकाशयति। स तु घटस्य उत्पत्तौ वा अथवा घटाकारमनसः मनोवृत्तेः घटाकारमनोवृत्तेः उत्पत्तौ उदासीनः। तस्य कार्यं किं? साक्षिणः पूर्वमिदम् उक्तम्, उदासीनत्वे सति बोद्धृत्वम्। उदासीनः सन् सः जानाति केवलम्। अनश्नन्नन्यः अभिजाकशीति इत्युक्तरीत्या केवलं वस्तुप्रकाशमात्रं तेन क्रियते। तत्र वृत्तेः उत्पत्तौ सः न कारणम्, अथवा अस्याः वृत्तेः अनन्तरं, वृत्तेरपि ज्ञानानन्तरं किं भविष्यति? तत्सर्वं साक्षिणः सम्बद्धं न। यथा दीपः वर्तते चेत् दीपः किं करोति? वस्तु प्रकाशयति। वस्तु प्रकाशनेन अग्रे किं भवति?
तत्प्रकाशस्य सम्बद्धः नास्ति। वस्तुप्रकाशानन्तरं यद्वा भवतु प्रकाशस्य कार्यं एतावदेव प्रकाशनमात्रम्। तत्र वस्तुगत्या तद्वस्तु तत्र अस्ति वा नास्ति वा तदपि साक्षिणा न विचार्यते। यथा आपणे रजतं वर्तते, देवदत्तः तद् रजतं जानाति, इदं रजतमिति ज्ञानम् उत्पद्यते। तद्वदेव शुक्तौ यदा रजतम् आरोपयति तदानीमपि इदं रजतमिति ज्ञानं जायते। तदानीं तदपि रजतं प्रकाशयति। पूर्वं तु रजतज्ञानं प्रमा आसीत्, इदानीं तु रजतं प्रातिभासिकं। तर्हि प्रातिभासिकं वा भवतु व्यावहारिकं वा यद्यथा वर्तते तत् प्रकाशनमात्रं तस्य कार्यम्। अस्तु, एतावता प्रकृते किमागतम् इति चेत् धीमयः अथवा मनोमयः घटः नास्ति इति न, ग्राहकः नास्ति इति न, सर्वस्यापि मनोमयस्य पदार्थस्य सर्वस्यापि ग्राहकः स एव। मनः मनोधर्माश्च अंतःकरणं तद्वृत्तयश्च साक्षिभास्याः भवन्ति। साक्षी एव भासयति। अत एव घटज्ञानोत्पत्तेरनन्तरम् अयं घटः इति प्रथमं ज्ञानं जातं, ततः परं घटज्ञानवान् अहम् इति ज्ञानं जायते। अत्र अस्मिन् ज्ञाने कः विषयः? घटज्ञानमेव विषयः। अयं घटः इति ज्ञाने घटः विषयः, घटज्ञानवान् अहम् इति ज्ञाने घटज्ञानं विषयः। अयं घटः इत्यत्र घटः मनसा गृहीतः, घटज्ञानं मनोधर्मः सः, अतः मनसा न दृश्यते। केन गृहीतः? साक्षिणा गृहीतः। तदुच्यते साक्षिभास्यस्तु धीमयः। अग्रे भवत्वेवं द्विविधं द्वैतम् अत्र कस्य हेयत्वं कस्य वा नेति कस्य वा न इति न ज्ञायते इत्याशङ्क्य जीवसृष्टस्यैव हेयत्वं इत्यभिप्रेत्य तस्य बन्धहेतुत्वं दर्शयति। एतावता यदर्थम् इयं सृष्टिः एतावता निरूपिता तस्य प्रयोजनम् उच्यते। यदर्थं सृष्टिः निरूपिता तस्य प्रयोजनम् उच्यते। किमर्थम् इदं निरूपणम् इत्युक्तौ द्विविधं द्वैतम् एतावता उक्तम्। द्विविधं द्वैतं नाम ईश्वरेण सृष्टं, जीवेन च सृष्टम्। अनयोर्मध्ये किं ग्राह्यं किं हेयम् तत्तु अस्माभिः न ज्ञायते खलु इति चेत् तदर्थमेव अयम् आरम्भः। कस्य हेयत्वं कस्य वा उपादेयत्वं? जीवसृष्टस्यैव हेयत्वं, जीवसृष्टं हेयं बन्धहेतुत्वात्। ईश्वरसृष्टस्तु सः बन्धहेतुर्न भवति, स्वरूपमात्रं सृष्टं। भोक्तृधीवशाद् यत् सृष्टं तदेव भोक्तुः बन्धं जनयति। जीवसृष्टं वस्तु मनोमयः धीमयः इत्यादि शब्दैरुक्तं तदेव बन्धहेतुत्वात् हेयं, तस्य बन्धहेतुत्वं दर्शयति। कस्य इत्युक्तौ जीवस्य जीवसृष्टं द्वैतमेव अस्य बन्धहेतुः, अतः तस्य हेयत्वं। तदपि साधयति इतः परम् अन्वयो व्यतिरेकाभ्यां धीमयो जीवबन्धकृत्। सत्यस्मिन् सुखदुःखे स्तः तस्मिन् न सति न द्वयम्। अन्वय व्यतिरेकाभ्याम् इदं सिद्ध्यति धीमयः जीवबन्धकृत्। जीवस्य बन्धने कारणं किम्? द्वौ घटौ स्तः इति पूर्वमुक्तम्, अथवा योषित् द्विविधा योषित् इत्युक्तम्। अनयोर्मध्ये बन्धहेतुः कः? ईशसृष्टः मृन्मयः पदार्थो वा जीवसृष्टः मनोमयः पदार्थो वा इति चेत् जीवसृष्टः मनोमयपदार्थ एव बन्धहेतुः।
कथमेतदुच्यते इति चेत् कार्यकारणभावो हि लोके अन्वयव्यतिरेकाभ्यां सिद्ध्यति। यथा दण्डः घटस्य कारणमिति कथमुच्यते? दण्डसत्त्वे घटसत्त्वं, दण्डाभावे घटाभावः इति अन्वयव्यतिरेकसहचराभ्यां दण्डस्य घटकारणत्वं निश्चीयते। तद्वदेव अत्रापि मनोमयस्य द्वैतस्य सत्त्वे बन्धः, तदभावे तदभावः इत्यन्वयव्यतिरेकाभ्यां सिद्ध्यति। अन्वयव्यतिरेकौ अग्रे प्रदर्श्येते। अन्वयव्यतिरेकाभ्यां श्रीमयो जीवबन्धकृत् सत्यस्मिन् सुखदुःखे स्तः तस्मिन् न सति न द्वयम्। अन्वयव्यतिरेकावेव दर्शयति सत्यस्मिन् इति। अस्मिन् जीवसृष्टे मानसप्रपञ्चे सति विद्यमाने सुखदुःखे स्तः न भवतः, सुखदुःखे स्तः भवतः, असति तु तस्मिन् न द्वयं सुखं दुःखं वा नास्ति इत्यर्थः। जीवसृष्टः मानसः प्रपञ्चः, मानसः पदार्थो वा अस्ति चेत् सुखं दुःखं वा जायते, तन्नास्ति सुखं दुःखं वा न जायते। अत एव पूर्वम् एतदुक्तं, मनसा असम्बद्धं यत्किञ्चित् तटस्थं तिष्ठति चेत् तदस्माकं सुखं दुःखं वा नैव जनयति। यदा मनसा सह सम्बद्धं तदैव सुखं दुःखं वा। इतः परमपि इदं ग्रन्थकारः बहुधा प्रपञ्चयति। मनोमयस्य सृष्टिः कदा भवति? मनसा सम्बन्धे सति। यद् मनसा सम्बद्धं तदानीमेव तद् बन्धजनकम्। अस्मिन् जीवसृष्टे मानसप्रपञ्चे सति विद्यमाने सुखदुःखे स्तः भवतः, तस्मिन् असति न द्वयं। तस्मिन्, तस्मिन् इत्युक्तौ जीवसृष्टे मानसप्रपञ्चे असति न द्वयं सुखं दुःखं वा न भवति। तच्चेदानीम् उपपादनीयं वर्तते। ननु इत्यादिना अग्रिमं भागं श्वः अनुवर्तयामः। भवतां प्रश्नानाम् अवसरः पृच्छन्तु। महोदय, अत्र व्यञ्जकः व्यङ्ग्यः अस्मिन् श्लोके न सम्यक् अवगतम्। हा, अस्मिन् श्लोके अस्मिन् श्लोकस्य अर्थः व्यञ्जको वा इति वा? आमाम्। व्यञ्जकः नाम अभिव्यञ्जकः, व्यङ्ग्यः अभिव्यङ्ग्यः। प्रकाशः किं करोति? विषयं प्रकाशयति। इदं विषयप्रकाशनमेव अभिव्यञ्जनम्, अभिव्यक्तिः इत्युच्यते। विषयः अभिव्यङ्ग्यः, प्रकाशः अभिव्यञ्जकः। व्यञ्जक इति वा अभिव्यञ्जक इति वा कुत्र प्रयुज्यते? पूर्वमेव तद् वर्तते, किन्तु तत्प्रकाशो न जातः। एवञ्च अयं पूर्वं विद्यमानस्यैव वस्तुनः प्रकाशः व्यक्तिः, अभिव्यक्तिः, अभिव्यञ्जनम् इत्युच्यते। यस्य अभिव्यक्तिर्भवति तदभिव्यङ्ग्यं, यः अभिव्यञ्जयति सः अभिव्यञ्जकः। स्पष्टं खलु? आम्। अग्रे महोदय, द्वाविंशतिः श्लोकस्य अर्थः सम्यक्तया न अवगतम्। प्रियो प्रिय इति वा? आम्। प्रियो प्रिय उपेक्ष्यश्चेत्याकारा मणिदास्त्रयः सृष्टा जीवैः ईशसृष्टं रूपं साधारणं त्रिषु। मणिगाः, मणिगाः इत्युक्तौ मणिनिष्ठाः, मणौ विद्यमानाः इत्यर्थः। के आकारत्रयाः, त्रयः आकाराः के ते? प्रियः, अप्रियः, उपेक्ष्यः। अर्थात् प्रियत्वम्, अप्रियत्वम्, उपेक्ष्यत्वम् इति त्रयः आकारभेदाः। एक एव मणिः कस्यचित् प्रियो भवति। कुतः? तत्र प्रियत्वम् अस्ति।
स एव मणिः अन्यस्य अप्रियो भवति। कुतः? तत्र अप्रियत्वम् अस्ति। अस्ति इत्यस्य कोऽर्थः? तेन सृष्टं। यस्य प्रियं भवति तेन प्रियत्वं सृष्टं, यस्य अप्रियं भवति तेन अप्रियत्वं सृष्टम्। एवं यः उपेक्षते तेन उपेक्ष्यत्वं सृष्टम् इति त्रयः आकाराः मणेः सृष्टा जीवैः। एवं त्रयः आकाराः जीवैः सृष्टाः। ईशसृष्टं रूपं साधारणं त्रिष्वपि ईशसृष्टं रूपं साधारणम्। ईशसृष्टं रूपं नाम यः मणेः आकारः स तु त्रिष्वपि साधारणं। यस्य प्रियं भवति, अप्रियं भवति, उपेक्षं भवति, मणिस्वरूपम् उभय त्रिष्वपि स्थानेषु समानमेव। प्रियः इति कारणेन मणेः स्वरूपे कोऽपि व्यत्यासः न जातः, परिवर्तनं न जातम्। स्पष्टं वा? मम एव यथा एकं वस्तु प्रियं भवति इत्युक्तौ तावता तस्मिन् वस्तुस्वरूपे किं जातं? कः अन्यथा भावः कः जातः? न जातः कोऽपि। अग्रे षड्विंशतिः श्लोके प्रमायाः विषये यत् शङ्का अस्ति तत् किमिति कः श्लोकः? षड्विंशतिः पञ्च प्रमायाः षड्विंशतिः भ्रान्तिस्वप्न तद्वा? आम् आम् भ्रान्तिस्वप्नमनोराज्यस्मृतिष्वस्तु मनोमयम्। तत्र शङ्का क्रियते, यत्र प्रमाणेन प्रमात्मकं ज्ञानं जायते तत्र बाह्यस्य विषयस्य सत्त्वात् विषयः भौतिकः भवति, मनोमयः कथम्? यथा मृण्मयः घटः वर्तते चेत् तर्हि सः घटः प्रमायाः विषयो भवति। तत्र प्रमाविषयीभूतः घटः न मनोमयः। कुतः? स्वतः एव तत्र मृण्मयः घटः अस्ति। कुत्र भवति मनोमयत्वं? कुत्र भवति? बाह्यस्य विषयस्य अभावे मनोमयस्य प्रसक्तिः। यथा भ्रान्तौ विषयः मनोमयः। कुतः? बाह्यस्य तस्य अभावात्। इदं रजतम् इति ज्ञाने, भ्रान्तिज्ञाने रजतं मनोमयं। कुतः? यतः तत्र वास्तवं रजतं नास्ति। एवं स्वप्नेपि तथैव, मनोराज्येपि मनसा यत् कल्पनं क्रियते तत्रापि विषयसत्ता नास्ति। स्मृतौ अपि विषयः सन्निहितो न भवति। एवञ्च एतेषु ज्ञानेषु मनोमयत्वम् अस्ति। किन्तु अयं घटः इत्यादि प्रमात्मकं यत् ज्ञानं जायते तत्र बाह्यविषयस्यैव सद्भावात् मनोमयत्वं न वक्तव्यम् इति शङ्का। श्रूयते खलु? आम् महोदय। कोऽपि वशिष्ठो वा प्रश्नाः सन्ति वा इतोपि? नास्ति महोदय। इदानीं नास्ति महोदय। अस्तु, समापयतु। नमः श्रीशङ्करानन्द गुरुपादाम्बुजन्मने सविलासमहामोह ग्राहग्रासैककर्मणे ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। नमो नमः महोदय। अस्तु।
यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्ता शारदां प्रणमामि।